హరిహి ॐ శ్రీమన్నారాయణయము డబ్బ ఏడో దశకము జరసంధాదులతో యుద్ధము ముచుకుందుని అనుగ్రహించుట శైరంధ్ర్యాస్తదనుచిరం స్మరాతురాయాహ సైరంధ్రియాస్తదనుచిరం స్మరాతురాయాహ యతో భూసులలితముద్ధవేన सार्धं ललितमुद्धवेन सार्धम् आवासं त्वदुपगमोत्सवं सदैव आवासं त्वदुपगमोत्सवं सदैव ध्यायन्त्याः प्रतिदिनवाससज्जिकायाः ध्यायन्त्याः प्रतिदिनवाससज्जिकायाः सैरन्द्रियास्तदनुचिरं स्मरातुरायाः यातो सललितमुद्धवेन सार्धम् आवासं त्वदुपगमोत्सवम् सदैव ध्यायन्त्याः उपगते, उपगते। त्वयि पूर्णमनोरथा प्रमदसम्भ्रमकं प्र पयोधराम् प्रमदसम्भ्रमकं प्रपयोधराम् विविधमाननमादधति मुदा विविधमाननमादधति मुदा रहसितां रमयां चकृषे सुखं रहसितां रमयां चकृषे सुखम् उभगलेर्वयि पूर्णमनोरथाम् प्रमदसं भ्रमकं प्रपायोधरां विविधमाननमादधती मुदा रहसितां रमयाम् चकृषे सुखम् पृष्ठावरं पुनरसाववृणोद्वराकी पृष्ठावरं पुनरसाववृणोद्वराकी भूयस्त्वया सुरतमेव निशान्तरेषु भूयस्त्वया सुरतमेव निशान्तरेषु सायुध्यमस्त्विति वदेद्बुध एव कामम् युध्वमस्त्वति वदेद्भुद एव कामं सामीप्यमस्त्वनिचमित्यपि नाब्रवीत् किं न ना सामीप्यमस्त्वनिचमित्यपि ब्रवीत् किम् पृष्ठावरं पुनरसाववृणोद्वराकी भूयस्त्वया सुरतमेव निशान्तरेषु सायुध्यमस्त्विति वदेद्बुध एव कामम् सामीप्यमस्त्वनि समित्यपि नाब्रवीत् किम् ततो भवान् देवनिशासु कासुचिन् तथो भवान् देवनिसाचु काचु कासुचिन्मृगी का मृगी दृशं तां कासुचिन् मृगी दृश्यं तां निभृतं विनोदयन् निभृतं विनोदयन् अधादुपश्लोक इति श्रुतं सुतम् अधाधुपश्लोक इति श्रुतं सुतं सनारदात् सात्वन्त्रविद्बभौ सनारदात् सात्वत तन्त्रविद्भवौ ततो भवान् देवनिशासु काशुचिन् भृगीदृशं ताम् निवृतं विनोदयन् अदादुपश्लोक इति श्रुतं सुतं नारदात् सात्वन्त्रविद्बौ अक्रूर मन्दिरमितोथ बलोद्धवाभ्याम् अक्रूर मन्दिर बलोद्धवाभ्याम् अभ्यर्चितो बहुनुतो मुदितेन तेन अभ्यर्चितो बहुनुतो मुदितेन तेन एनं विसृज्य विपिना ैनं विसृज्य विपिना गता पाण्डवेयवृत्तं विवेदिता पाण्डवेयवेदिता तथा धृतराष्ट्रचेष्टां तथा धृतराष्ट्रचेष्टाम् अक्रूरमन्दिरमितोथ बलोधृगाभ्याम् अभ्यचितो बहुनुतो मुदितेन तेन येनं विसृज्य विपिनागत पांडवेय पाण्डवेय वृत्तम् विवेदित तदा धृतराष्ट्र चेष्टाम् विघाता ज्ञामातुः विघाताज्ञा मातुः परमसुहृदो भोजन परमसुहृदो भ्रु भो भोजन जरासन्धे रुन्धत्य जरासन्धे रुन्धत्य नवधिरुषान्धेथ मधुरां नवधिरुषाण्डेथ मधुरां रथाद्यैर्दोर्लब्धैः कतिपय बलस्त्वं बलयुतः कतिपय बलस्त्वं बलयुतः त्रयो विंशत्यक्षौहिणी त्रयोविंशत्यक् ौहिणी तदुपनीतं समहृथाः तदुपनीतं समहृथाः विघाताज्ञा मातुः परमसुहृदो भोजनृपतेः जरासन्धेरुन्धत्यनवधिरुषाण्डेथ मधुराम् रदाद्यैर्दुर्लब्धैः बलस्त्वं बलयुतः तयो त्रयोविंशत्यचौहिणी तदुपनीतं समकृताः बद्धं बलादथा बलम् बद्धं बलादथ बलेन बलोत्तरं त्वं बलेन बलोत्तरं त्वं भूयो बलोद्यमरसेन भूयो भलोद्यमरसेन मुमोचितैनं मुमोचितैनं निःशेषदिग्जया निःशेषदिग्जया समाहृत विश्वसैन्यात् समाहृत विश्वसैन्यात् कोण्यस्ततो हि कोण्यस्ततो हि बलपौरुषवांस्तदानीं भल पौरुषवांस्तदानिं बलपौरुषवांस्तदानिं बद्धं बलेन बलोत्तरं त्वं भूयो बलोद्यमरसेन मुमोचितैनं निःशेषदिग्जय समाहृतविश्वसैन्यात् कोण्यस्ततो हि बलपौरुषवां तदानीं भग्नः भग्न स नृपैः प्रणुन्नो नृपैः पुरनुन्नो युद्धं त्वया व्यधित युद्धं त्वया व्यधित षोडसकृत्व एवं षोडशकृत्व एवम् अक्षौहिणी शिव शिवास्य अक्षौहिणी शिव शिवास्य जघन्थविष्णो जघन्थविष्णो शम्भूयसैकनवति त्रिशतं तदानीं शम्भूयसैकनवति त्रिशतं तदानीं भग्नस्य लग्नहृदयोऽपि नृपै प्रणुन् युद्धं त्वया व्यथित षोडश कृत्व एवम् अक्षौहिणी शिव शिवास्य जघन्थ विष्णो सम्भोयसैकनवतित्रिशतं तदानीम् अष्टादशे समरे अष्टादशे समरे समुपेयुषित्वं समुपेयुषित्वं दृष्ट्वा पुरोथ दृष्ट्वा पुरोथ यवनं यवनत्रिकोट्या यवनं यवनत्रिकोट्या त्वष्ट्राविधाप्य ष्टा विधाप्य परमासु पयोधिमध्ये परमासु पयोधिमध्ये तत्राथ योगबलतः तत्राथ योगबलतः स्वजनाननैषीः स्वजनाननैषीः अष्टादशेष्य समरे समपेयुषि त्वां त्वं hmm. दृष्ट्वा पुरोथ यवनं यवनत्रिकोट्या दृष्ट्वा विधाप्य पुरमासु पयोधिमध्ये योगबलतः स्वजनाननैषीः पद्भ्यां त्वं पद्ममाली पद्म्या पद्ममाली चकित इव पुरान्निर्गतो धावमानो चकित इव पुनर्निर्गतो धावमानो म्लेच्छे सेनानुयातो म् म्लेच्छे सेनानुयातो से वध सुकृतविहीनेन शैलेन न्यलैषीः वध सुकृत विहीनेन शैलेन्यलैषीः सुप्तेनाघ्र्या हतेन सुप्ते हतेन द्रुतमत मुचुकुन्देन द्रुतमत मुचुकुन्देन भस्मी भस्मीकृतेस्मिन् भस्मीकृतेस्मिन् भूपायास्मै गुहान्ते भूपायास्मै गुहान्ते सुललितवपुषा सुललितवपुषा तस्थिषे भक्तिभाजे तस्थिषे भक्तिभाजे पद्म्यां त्वं पद्ममाली चकित इव पुराणि निर्गतो धावमानो नेच्छे सेनानुयातो वध सुकृतविहीनेन शैले न्यलैषी सुक्तेन्याङ्ग्राहतेन द्रुतमतमुचुकुन्देन भस्मीकृतेऽस्मिन् भोपायास्मै गुहान्ते सुललितवपुषा तस्तिषे भक्तिभाजे ऐक्ष्वाकोऽहम् ऐक्ष्वाकोऽहं विरक्तोऽस्म्यखिल नृपसुखे विरक्तोऽस्मखिल नृपसुखे त्वत्प्रसादैककाङ्क्षी त्वत्प्रसादैककाङ्क्षी हा देवेति स्तुवन्तं हा देवेति स्तुवन्तं वरविततिषुतम् वरविततिषुतं निःस्पृहं वीक्ष्य हृष्यन् निस्पृहं वीक्ष्य हृष्यन् मुक्ते स्तुल्यां च भक्तिं लां धुत धुत सकलमलां मोक्षमप्यासु दत्वा मोक्षमप्यासु दत्त्वा कार्यं हिंसा विशुद्ध्यै कार्यं हिंसा विशुद्धै विशुद्ध्यै विशुद्ध्यै तपयिति च तपयति च तदा प्रार्थ लोकप्रतीत्यै तदा प्रार्थ लोकप्रतीत्यै ऐक्ष्वाकोऽहं विरक्तोस्म्यसुखे त्वत्प्रसादैककाङ्क्षी देवेति स्तुवन्तं बल वितति सुतं निःस्पृहं वीक्ष्य हृष्यन् मुक्ते स्तुल्यां च भक्तिं धृतसकलमलां मोक्षमप्यासु दत्त्वा कार्यं हिंसा विशुद्ध्यै तप इति च तदा प्रार्थलोक तदनु तदनुमथुरां गत्वा हत्वा च चमों यवनाहृतां गत्वा हत्वा च मों यवनाहृतां मगधपतिना मार्गे मगधपतिना मार्गे सैन्यैः पुरेव वरितः सैन्यैः पुरेव वनिवारितः चरमविजयं चरमविजयं दर्पायास्मै प्रदाय पलायितो दर्पायास्मै प्रदाय पलायितो जलधिनगरीं यातो जलधिनगरीं यातो वातालयेश्वर पाहि माम् वातालयेश्वर पाहि माम् तदनु मधुरां गत्वा हत्वा च मूं यवनाहृतां मार्गे सैन्यैः पुरेव निवारितः చరమ విజయం దర్పయ యాస్మై ప్రదాయ ఫలాయితో జలధి నగరీం యాతో వాతాళయేశ్వర పాహి మాం జరాసంధాదులతో యుద్ధము ముచుకుందుని అనుగ్రహించటాను డెబ్బది ఏడవ దశకం సమాప్తము నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಲಕ್ಷ್ಮೀನಾರಾಯಣ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಹರಿ ಓ ಹರಿ